श्री उत्तरचरित्रस्य ऋषि महासरस्वती देवता अनुष्टुप् छन्दः भीमा शक्तिः ब्राह्मणी बीजम् सूर्यस्तत्त्वम् सामवेदस्वरूपम् महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः घण्टा शूलहलानिशङ्खमुसले चक्रम् धनुस्सायकम् हस्ताब्जैर्दधतीम् घनान्तविलसत् शीतांशुतुल्यप्रभाम् गौरीदेहसमुद्भवाम् त्रिजगताम् आधारभूतामहा पूर्वामत्र सरस्वतीमनुभजे शुम्भाजैत्यार्विनी ॐ नमश्चण्डिकायै ॐ शिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्याम् शचीपतेः त्रैलोक्यम् यज्ञभागाश्च ऋतामवताश्रया तावेव सूर्यताम् तद्वक्तधिकारम् तदैन्दवम् कौबेरमदयाम्यम् च चक्राते वरुणस्य च तावेव पवनर्धिम् च चक्रतुर्वह्निकर्म च ततो देवाविनिर्धूता भ्रष्टराज्याः पराजिताः ऋताधिकारान् सदशान्ताभ्याम् सर्वे निराकृताः महासुराभ्याम् ताम् देवीम् संस्मरन्त्यपराजिताम् तयास्माकम् वरो दत्तो यथापत्सु स्मृताखिलाः भवताम् नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिम् देवा हिमवन्तम् नगेश्वरम् जग्मुस्तत्र ततो देवीम् विष्णुमायाम् प्रतुष्टुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततम् नमः नमः प्रकृत्यै भद्रायै नियताः प्रणता स्मृताम् रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्द्ररूपिण्यै सुखायै सततम् नमः कल्याण्यै प्रणताम् वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृताम् लक्ष्मी शशवाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततम् नमः अतिसौम्यादिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शक्त्या नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्रे भूतानां चाखिलेशिया भूतेषु सर्वतस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृष्णमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः पूर्वमेष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभे कृतेश्वरी शुभानि भद्राण्यभिहन्तु चापदा या साम्प्रतम् चोद्धतदैत्यतापितै रस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिषुवाच एवम् स्तवादियुक्तानाम् देवानाम् तत्र पार्वती स्नातुमभ्यायौतो ये जाह्नव्या नृपनन्दन सा प्रवीत्तान् सुरान् सुरभवद्भिः स्तूयते त्रका शरीरकोशतश्चास्या समुद्भूता प्रवीच्छिवा स्तोत्रम् ममैतत्क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यस्तस्या पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्याम् निर्गतायान्तो कृष्णाभूतापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकाम् परम् रूपम् बिभ्राणाम् सुमनोहरम् ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनुशुम्भयोः ताभ्याम् शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराजो भासयन्ती हिमाचलम् नैव तादृक्वचिद्रूपम् दृष्टम् केनचिदुत्तमम् न्यायताम् काप्यसौ देवी क्रियताम् चासुरेश्वरम् श्रीरत्नमतिचार्वङ्गी द्योतयन्ती दिशस्पृशा सा तु तिष्ठति दैत्येन्द्र ताम् भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतम् भान्ति ते गृहे ऐरावतः समानीतो गजरत्नम् पुरन्दरात् पारिजाततरुश्चायम् तथैवोच्चैश्रवाहया विमानम् हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतम् यदासीद्वेदसोद्भुतम् निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्कीनिम् ददौ चाद्यर्मालामम्लानपङ्कजाम् छत्रम् ते वारुणम् गेहे काञ्चनसराभितिष्ठति तथायम् स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरीशत्वयारिता पाशः सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्दिजाताश्च समस्ता रत्नजातयः वह्निरमितौ तुभ्योमग्निशौचे च वाससि एवम् दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते श्रीरत्नमतिशा कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भः सतता चण्डमुण्डयोः प्रेषयामास सुग्रीवम् दूतम् देव्यामासुरम् इति चेति च वक्तव्या सा गत्वा वचनान्मम यथा चाभ्येति सम्प्रीत्या तथा कार्यम् त्वया लघु सतत्र गत्वा यत्रास्ते शय्योद्देशेति शोभने
सा देवी ताम् ततः प्राहुर्दक्षिणम् मधुरया गिरा दूत उवाच देवी दैत्येश्वर शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहम् प्रेषितस्तेन त्वत्सकाशम्यागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यादि सया शृणुष्वतो मम त्रैलोक्यमखिलम् मम देवावशानुगाः यज्ञभागानहम् सर्वान् प्राश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्निशेषतः तथैव गजरत्नम् च ऋत्वा देवेन्द्रवाहनम् क्षीरोदमतनोद्भूतमश्वरत्नम् ममापरैः उच्चैश्रवसौम्यम् तत्प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूताम् त्वाम् देवी लोके मन्यामहे वयम् सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् माम् वाम् माम्यम् वापि निशुम्भमुरुविक्रमम् मयत्वम् चञ्चलापाङ्गी रत्नभूतासि वै यतः परमैश्वर्यमतुलम् प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहताम् व्रज ऋषिरुवाच इत्युक्त्वा सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा येदम् धार्यते जगतो देव्युवाच सत्यमुक्तम् त्वया नात्र मिथ्या किञ्चित् त्वयोदितम् त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किम् त्वत्र यत्प्रतिज्ञातम् मिथ्या तत्क्रियते कथम् श्रूयतामल्पबुद्धित्वा प्रतिज्ञाया कृता पुरा यो माम् ज्येष्ठसङ्ग्रामे यो मे दर्पम् व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र नृशुम्भो वा महासुरः माम् जित्वा किम् चरेणात्र पाणिम् गृह्णातु मे लघु दूत उवाच अवलिप्तासि मयैवम् त्वम् देवि ब्रूहि महाकृता त्रैलोक्ये कः पुमान् सृष्टेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानाम् सर्वे देवान वै युधि तिष्ठन्ति सम्मुखे देवी किम् पुनः स्त्री त्वमेकिका इन्द्राद्याः सकला देवास्तस्थुर्येषाम् न संयुगे शुम्भादीनाम् कथम् तेषाम् श्रीप्रयासस्य सम्मुखम् सा त्वम् गच्छ मयैवोक्ता पार्श्वम् शुम्भनिशुम्भयोः एषाकर्षणनिर्धूतो गौरवामागमिष्यसि देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान् किम् करोमि प्रतिज्ञामे यदनादोषिता पुरा स त्वम् गच्छ मयोक्तम् ते यदेतत्सर्वमारतः तदा चक्ष्वासुरेन्द्राय स च युक्तम् करोतु गतो जगदम्बार्पणमस्तु नमश्चण्डिकायै ॐ ऋषिरुवाच इत्याकर्णवचो देव्या सदूतो मर्षपूरितः समाजश्च समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट्टतः सक्रोधप्राह दैत्यानामधिपम् धूम्रलोचनम् हे धूम्रलोचना श्रुत्वम् स्वसैन्यपरिवारितः कामानय बलात्कृष्टाम् एषाकर्षणविफला तत्प्राग्रान्तः कश्चित् यदि वोत्तिष्ठते परः सः हर्तव्यो मरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रम् स दैत्यो धूम्रलोचना वृतश्रेष्ठ्या सहस्राणाम् असुराणाम् धृतम् ययौ स दृष्ट्वा ताम् ततो देवीम् तुहिनाचलसंस्थिताम् जगादोच्चैश्वर्याहीति मूलम् शुम्भनिशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्मयान्वेष केशाकर्षणविफलाम् देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलानयसि मामेवम् ततः किम् ते करोम्यहम् ऋषिरुवाच इत्युक्तस्वोऽभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तम् भस्म सा चकाराम्बिका तथा अथ क्रुद्धम् महासैन्यमसुराणाम् तथाम्बिका वर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधैः ततो दुर्धकोपात् ज्ञात्वा नादम् सुभैरवम् पपातासुरसेनायाम् सिंहो देव्या सुवाहना कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् स्वजान् महासुरान् केषाञ्चित्पाण्यामासो नखैः कोष्ठानि केशरि तथा प्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ चतुरम् कोष्ठादन्येषाम् धृतकेसरः क्षणेन तद्बलम् सर्वम् स्वयम् नीतम् महात्मना तेन केशरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरम् देव्या निहतम् धूम्रलोचना
लोचनम् बलम् चोक्षितम् कृष्णम् देवी केसरिणा तथा चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास चतौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्भौभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयताम् लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैर्विनिहन्यताम् तस्याम् हतायाम् दुष्टायाम् सिंहे च विनिपातिते शीघ्रमागम्यताम् बद्ध्वा गृहीत्वा तामताम्बिकाम् जगदम्बार्पणमस्तु ॐ नमः चण्डिकायै ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेतायुरभ्युत्थितायुधाः दर्शुस्ते ततो देवीमीषद्धासाम् व्यवस्थिताम् सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा ताम् सनादातुमुद्यमम् चक्रुरुद्गताः आकृष्टचापासिधरास्तथा नेतत्समीपकाः ततः कोपम् चकारोच्चैरम्बिका तानरीम् प्रति कोपेन चास्यावरणम् मसीवर्णमभूत्तदा विपुलीकुटिलास्तस्या ललाटफलकान्तृतम् कालीकरालवदना विनिष्क्रान्तासि पाशिनी विचित्रघटवाङ्गदा नरमाला विभूषणा वीर्यचर्मपरिधाना शुष्कमांसाति भैरवा अतिविस्तारवदना जिह्वादलनभीषणा निमग्ना रक्तनयना नादा पूरितदिग्मुखा सा वेगेनाभिपता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणाम् भक्षेत तद्बलम् पार्ष्णिग्राहाङ्कुशग्राही योधघण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधम् तुरगैरथम् सारथिना सह निक्षिप्यवक्त्रेक्षणैश्चर्वयन्त्यधिभैरवम् एकम् जग्राहकेशेषु ग्रीवायामथ चापलम् पादेनाक्रम्य चैवान्यमुरुसान्योपबोधयत तैर्मुक्ता निजशस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राहशनैर्मथितान्यपि बलिनाम् तत्बलम् सर्वमसुराणाम् दुरात्मनाम् ममर्ता भक्षयश्चान्यान्यांश्चाताडयत्तथा असिनानेता केचित् खड्वाङ्गताडिताः जन्मोर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलम् सर्वमसुराणाम् निपातितम् दृष्ट्वा चण्डो विदुद्रावो ताम् कालीमतिभीषणाम् शरवर्षैर्महाभीमैर्भीमाक्षीम् ताम् महासुरा चादयामास चक्रैश्च मुण्डक्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखम् बभुर्यथार्कबिम्बानि सुबहूनि घनोदरम् ततो जहासातिरुषा भीमम् भैरवनादिनी कालीकरालवक्त्रान्त दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहम् देवी चण्डमधावत गृहीत्वा चास्तकेशेषु शिरस्तेनासिनाञ्चिनतो अधमुण्डोऽभ्यधावत्ताम् दृष्ट्वा चण्डम् निपातितम् तमप्यपातयद्भूमौ सा खड्गाभिहतम् वृषा अधशेषम् ततः सैन्यम् दृष्ट्वा चण्डम् निपातितम् मुण्डम् दिशो भेजे भयातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च काः प्रचण्डाट्टासौ मिश्रमभ्येत्य चण्डिकाम् मया कवातो वरुतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयम् शुम्भम् निशुम्भम् च हनिष्यसि ऋषिर्वाच काहानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीम् कल्याणी ललितम् चण्डिकावचा यस्माच्चण्डम् च मुण्डम् च गृहीत्वा तमुपागता चामुण्डे ततो लोके ख्याता देवी भविष्यति जगदम्बार्पणमस्तु ॐ नमः चण्डिकायै ॐ ऋषिर्वाच चण्डे जने दैत्ये मुण्डे च विघातिते बहुलेषु तु सैन्येषु क्षयितेषु सुरेश्वरः ततः कोपराधीनो चेता शुम्भप्रतापवान् उद्योगम् सर्वसैन्यानाम् दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः शतशीतिकायाः कम्बूनाम् चतुर्शीतिर्निर्यान्तो स्वबलैर्वृताः कोटिवीर्याणि 50 सुराणाम् कुलान् वै 100 कुलानि धौम्राणाम् निर्गच्छन्तु माज्ञया कालकादौ वृता मौर्याः कालकेयाः सदासुराः युद्धाय सज्जान् निर्यान्तु आज्ञया कृता मम इत्यान्याप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यो सहस्रैर्भुभिर्वृतः आयान्तम् चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् जास्वैः पूरयामासो धरणी गगनान्तरम् ततः सिंहो महानादो मतीव कृतवान् नृपो घण्टास्वनेन तन्नादो मम्बिका चोपबृंहयतो ननुजा सिंहघण्टानाम् नादा पूरितदिग्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितान्ना
तन्निनादमुपश्रुत्य दैत्यसैन्यैश्च चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूपो विनाशाय सुरक्षाम् भवायामरसिंहानाम् अतिवीर्यबलान्विताः ब्रह्मेषु गो विष्णूनाम् तथेन्द्रस्य च शक्तयः शरीरेभ्यो विधिश्वर्म्यो तद्रूपैश्चण्डिकाम् ययो यस्य देवस्य दुरूपम् यथा भूषणवाहनम् तद्वदेवैतच्छक्तिरसुरान् योद्धुमाययौ हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलौ आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते माहेश्वरी विशारूढा त्रिशूलवरधारिणी महायवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्यायौ दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्कृता शङ्खचक्रगदा शार्ङ्गो खड्गहस्ताभ्युपाययौ यज्ञवारामधुरम् रूपम् व्याबिभ्रतो हरेः शक्तिः साप्यायौ तत्र वाराही बिभ्रती तनुम् नारसिंहेन्द्रसिंहस्य बिभ्रती सदृशम् वपुः प्राप्ता तत्र शताक्षेपो क्षिप्तनक्षत्रसंहति वज्रहस्ताधैवैरी गजराशोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्तालीरीशानो देवशक्तिभिः अन्यतामुसुरा शीघ्रम् मम प्रीत्याह चण्डिकाम् ततो देवी शरीरात्तो विधिश्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शरदिनादिनी सा धूम्रजटिलो मीशानो मराजिका भूतत्वम् गच्छ भगवन् पार्श्वम् शुम्भन शुम्भयोः रोहिशुम्भम् शुम्भम् च दानवावति गर्वितौ ये चान्ये दानवा सर्व युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रोदधराम् देवाः सन्तो हविर्भुजा यूयम् प्रयातकालम् यदि जीवितुमिच्छत बलावधे पादत चेद्भवन्तो युद्धकाङ्क्षणः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयम् शिवदूतीति लोकेऽस्मिन् ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः शर्वाख्यातम् महासुराः अमहर्षा पूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शिरशक्तृष्टिवृष्टिभिः नवशुद्धतामर्षास्तान् देवीमुपरार्यः सा च तान् प्रैतान् बाणान् शूलशक्तिपरश्वरान् चिच्छेदल्याजमातो धनुर्मुक्तैर्महेषुभिः तस्या कृतस्तथा काली शूलपातविदारितान् खट्वाङ्गपोषितान् शालीन् कुर्वन्ती व्यचरत्रा कमण्डलजलाक्षेपो हतवीर्यान्हतौ च सा ब्रह्माणि जागरोच्छत्रून् येन येन स्मृतावती माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याजघानकौमारी तथा शक्त्यातिकोपना ऐन्द्रियकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिता पृथ्व्याम् हृदरौहप्रवर्षणा शुण्डप्रहारविध्वंसा दंशाकृष्टतमस्तथा वाराहमूर्त्यानिपतंश्चक्रेण च विदारिताः नखैर्विदारिता विश्रान्यान् भक्षयन्ती महासुरान् नारसिंही च चारालौ नादा पूर्णदिगम्बरा चण्डाट्टहासैरस्वः शिवदूत्यभिदूषिताः पेतुः पृथिव्याम् पतिताम् ताम् च खादात सा तदा इति मातृगणम् क्रुद्धम् वर्तयन्तम् महासुरान् विश्वाभिपायैर्विदैर्निष्ठुरदैवादिसैनिकाः पलायन परान् दृष्ट्वा दैत्यान् मातृगणाकृतान् योद्धुमभ्यायो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुरिता भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्याम् तत्प्रमाणस्तदासुरः युधे सकलापाणिरिन्द्रशक्त्या महासुरः ततश्चेन्द्रियस्ववज्रेण रक्तबीजमताडयत् पुरुषेणाहतस्याशु बहु शुश्रावशोणितम् समुत्तस्तुस्ततो योगाः तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि योधस्तत्र पुरुषा रक्तसम्भवाः समम् मातृभिरत्युग्र शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा रक्तम् पुरुषास्ततो जाता सहस्रशः वैष्णवी समरे चैनम् चक्रेणाभिजगानः तदया ताडयामासो ऐन्द्रितमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुद्रस्रावसम्भवैः सहस्रशो जगद्व्याप्तम् तत्प्रमाणैर्महासुरैः शक्त्या जगानकौमारी वाराही त्रियोदासिना माहेश्वरी त्रिशूलेन रक्तबीजम् महासुरम् सजाविगदयादित्यः सर्वा एवाहनत्पृथक् मातृः कोपस्माविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि
कपातो वै रक्तो हस्तेनासञ्छतसोऽसुराः तैश्चासुरासृक्सम्भूतैरसुरैः सकलम् जगतो व्याप्तमासीत् ततो देवा भयता जगमुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्रासत्वरा उवाच कालीम् चामुण्डे विस्तीर्णम् वदनम् कुरु मच्छस्रकात् सम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीक्षत्वम् वक्त्रेणानेन वेगिना रक्षयन्ती च रणे तदुत्पन्नान् महासुरान् एवमेष क्षयम् दैत्य क्षीणरक्तो गमिष्यति रक्ष्यमाणास्तया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा ताम् ततो देवी शूलेनाभिजगानतम् मुखेन काले जगृहे रक्तबीजस्य शोणितम् ततो सा वाजघानाथो गदया तत्र चण्डिकाम् न चास्या वेदनाम् चक्रे गदा पातोऽल्पिकामपि तस्याः तस्य देहात्तु बहु शुश्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीक्षति मुखे समुद्रिता यस्या रक्तपातान् महासुराः ताम् चकातात् चामुण्डा बहू तस्य च शोणितम् देवी शूलेन वज्रेण प्राणैरसभिरेष्टिभिः जगानरक्तबीजम् तम् चामुण्डापीतशोणितम् स्वपालमही पृष्ठे शस्त्रसङ्गसमागतः नीरक्तश्च महीपालो रक्तबीजो महासुरा तदस्ते हर्षमतुलो मुरापुस्तुदृशान्को तेषाम् मातृगणो जातो नर्तासिन्मतो तथा जगदम्बार्पणमस्तु। ॐ नमश्चण्डिकायै ॐ राजोवाचो विचित्रमिदमाख्यातम् भगवन् भवतानुमो देव्याश्चर्माहार्यम् रक्तबीजवदाश्रितम् भूयश्चेच्छाम्यहम् श्रोतुम् रक्तबीजे निपातिते चकारशुम्भो यत्कर्म शुम्भस्यातिकोपनः ऋषिर्वाच चकारकोपमधुरम् रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानम् महासैन्यम् विलोक्यामर्षमुद्भवन् अप्यरावन्निशुम्भोत मुख्ययासुरसेनया तस्याकृतस्तदा पृष्ठे पार्श्वयोश्च महासुराः तन्दष्टौष्टपराकृता हन्तुम् देवीमुपाययुः राजकाम् महावीर्य शुम्भोऽपि सुफलैर्गतः निहन्तुम् चण्डिकाम् कोपात् कृत्वा युद्धम् तु मातृभिः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोगरम् मेघयोरिव वर्षतोः तिच्छेदास्ताम् शरास्ताभ्याम् चण्डिका सुशरोत्करैः ताडयामास्ताङ्गेषु शस्त्रौघैरसुरेश्वरौ निशुम्भो निशितम् षड्गम् चर्मचादाय सुप्रभम् अताडयन्मूर्निसिंहम् देव्या वाहनमुत्तमम् ताडिदेवाहने देवी सुरप्रेणासिमुत्तमम् निशुम्भस्याश्चिच्छेद चर्मचाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिम् चिक्षेपसोऽसुरः रामप्यस्यचक्रे चक्रेणाभिमुखागताम् कोपाद्मातो निशुम्भोत शूलम् जग्राहदानवः आयानन्दम् पुष्पपातेन देवी तच्चाप्यचूर्णयो आविद्याचकराम् सोऽपि चिक्षेपचण्डिकाम् प्रति सापि देव्या शूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तम् नवायान्तम् दैत्यपुङ्गवम् आहत्य देवि बाणौ वैरपातयत भूतले तस्मिन्निपतते भूमौ निशुम्भे भीमविक्रमे रातर्यतीव सङ्क्रुद्धप्रयो हन्तुमम्बिकाम् सतथात्युच्चैर्गृहीतपरमायुधैः दुरैरष्टाविरुधैर्व्याप्याशेषम् बभौ नभा तमायान्तम् समालोक्य देवी शङ्खमवादयतो जाशब्दम् चापि धनुषश्चकारापीव दुःसहम् पूरयामास कुबोधयमण्डासुनेन च समसदैत्रसैन्यानाम् तेजो वधविधायिना तदसिंहो महानादैस्त्याश्रिते महामदैः पूरयामास गगनम् तथैव दिशो दिशो तत्काले समुत्पत्य गगनम् क्ष्मामताडयतो तराभ्याम् तन्निनादेन प्राक्ष्णास्ते तिरोहिताः अट्टाट्टाः समशिवम् शिवदूती चकारः तैः शब्दैः सुरास्त्रेषु शुम्भः कोपम् परम् ययौ दुरात्मनिष्ठचित्तेर्यायाराम्बिका यदा तदा जयत्यभेतम् देवैराकाशसंस्थितैः शुम्भेणागत्या शक्तिर्मुक्ता ज्वालादिभीषणा आयान्ति मन्दिकूटाभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तम् लोकत्रयान्तरम् निर्घातनिस्वनो घोरो जितवानवनीपते शुम्भमुक्तान् शरान् देवी शुम्भतत्रैतान् शरान्
चिच्छेदशतैरुद्रैशतशोतसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिषकानुतम् सदाव्यतो भूमो मूर्छितो निपपातः ततो शुम्भः सम्प्राप्यो चेतनामात्तकार्मुकः आचकांशदैर्देवी कालीं केशरणम् तथा पुनश्च कृत्वा बाहूनामयुतम् धनुजेश्वरा चक्रायुधैर्दतितश्चादयामास चण्डिकाम् ततो भगवती क्रुद्धा दुर्गा दुर्गाधिनाशिनी चिच्छेदतानि चक्राणि सशरैः सायकाम् चताम् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वै हन्तुम् दैत्यसेना समावृता तस्यापतिदैवाशु गदाम् चिच्छेद चण्डिका खड्गेन श्रुतारेण शतशूलम् समादते शूलास्तम् समायान्तम् निशुम्भमुरार्दनम् विव्यातशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्यस्ततोपरः महाबलो महावीर्यश्रेष्ठेति पुरुषो वदन् तस्य निष्क्रामको देवी प्रहस्य समवत्तः शिरश्चिच्छेद खड्गेन ततोसा उपदद्भुवि ततः सिंहश्चादोग्रम् दंष्ट्राक्षुण्णशिरोधरान् असुरान् तान् तथा काली शिवदूती तथा परान् कौमारी शक्तिनिर्भिन्ना केचिन्नेषुर्महासुराः ब्रह्माणि मन्त्रभूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना वेदुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डम् खण्डम् चक्रेण वैष्णव्या दानवाकृताः वज्रेण चेन्द्रियस्ताग्रौ नियुक्तेन तथा परे केचिद्विनेश्रुतसा केचिन्नष्टाहवाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः जगदम्बार्पणमस्तु ओम् नमश्चण्डिकायै ओम् ऋषिरुवाच निशुम्भम् नेतम् दृष्ट्वा भ्रातरम् प्राणसंहितम् हन्यमानम् बलम् चैव शुम्भः क्रुद्धो ब्रवीतः बलाबले पादुष्टे त्वम् मातुरके गर्वमाव अन्यासाम् बलमाश्रित्य युद्धसे याति मानिनि देव्युवाच एकैवाहम् जगत्यत्र द्वितीया काममापरा अश्विङ्गादुष्मन्येव विशन्त्यो मद्विभूतया ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्या सनूरगूरेकैवासीत् तथाम्बिका देव्युवाच अहम् विभूत्या बहुवीर्यरूपैर्यदा तदा तत्सम्प्रतम् नैकैव तिष्ठाम्याजौ स्थिरो भव ऋषिरुवाच ततः प्रवृत्ते युद्धम् देव्या शुम्भस्य चोभयोः पश्यताम् सर्वदेवानामसुराणाम् च दारुणम् शरवर्षैशतैः तथास्त्रैश्चैव दारुणैः त्रयोर्युद्धमभूय सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशो मुमुचेयान्यसाम्बिका प्रभञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी प्रभञ्जलिवेर्योग्रो हुङ्कारोच्चारणादिभिः ततः शरशतैर्देवी माच्छादयतसोऽसुरा सापि तत्कुपिता देवी धनुश्चिच्छेद चेषुभिः छिन्ने धनुषदैत्येन्द्रस्तथा शक्तिमधारते चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रम् जभान्मरो अद्भुतावतता देवीम् दैत्यानामधिपेश्वरा तस्यापतिदैवाशु खड्गम् चिच्छेद चण्डिका धनुर्मुक्तैश्चितैर्बाणैश्चरणचार्कपरामलम् अदाश्वसदा दैत्यश्चिन्नधन्वाभिसारथि जग्रामुद्गरम् घोरमम्बिकानिधनो दता चिच्छेदापतस्तस्य मुद्गरम् निहितैश्वरैः तथापि सोऽप्यदावत्ताम् मुष्टिमुद्यम्य वेगवान् समुष्टिमादयामास हृदये दैत्यपुङ्गवः देव्या सञ्जापिता देवी तलेनोरसदाडयो तदप्रहाराभ्यतो निपपातमहीवले दैत्यराज सहसा पुनरेव सहोत्तता उत्पत्य च प्रवीर्योच्चैर्देवीम् गगनमास्थिता तत्रापि सा निराधारा युधे तेन चण्डिका नियुद्धम् भेददा दैत्यश्चण्डिका च परस्परम् चक्रतु प्रथमम् सिद्ध मुनिविस्मयकारकम् ततो नियुद्धम् सुचरम् कृत्वा तेनाम्बिकासो उत्पात्य प्रभावयामास चिक्षेपधरणीतले स क्षिप्तो धरणीम् प्राप्य मुष्टिमुद्यमवेगा अभ्यधावत दुष्टात्मा चण्डिकाग्नेशया समायान्तम् ततो देवी सर्वदैत्यजनेश्वरम् जगत्याम् पादयामास विद्वा शूलेन वक्षसि सर्वदासुपमातोर्व्याम् देवी शूलाग्रवृक्षतः चालयन् सकलाम् कृतगीम् सापृद्वीपाम् सपर्वताम् ततः प्रसन्नमयम् तस्मिन् दुरात्मनि व्यवस्वास्यमतीवापो निर्मलम् चापवन्वः उत्पातमेघासोल्काये प्रागासंश्लेषमम्ब्युः श्रेतो मार्गवाहिन्यस्तथा संसत्रपादते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः तपोवर्ण्यते तस्मिन् गन्धर्वागतम् युः अवादयन्तु दैवान्येन दुष्टाप्सरोगणाः वो पुण्या तदा वाता सुप्रभो भूद्दिवाकरः यज्जदुष्टाग्नेः शान्ताः शान्तादिजनितस्वनाः जगदम्बार्पणमस्तु ओम् नमश्चण्डिकायै ओम् ऋषिरुवाच
देव्यावते तत्र महासुरेन्द्रे सेन्द्रासुरावन्निपुरोगमास्ताम् कात्यायनीम् तुष्टवरिष्ठलाभाविकाशवक्ताब्जविकाशिताशाः देवी प्रपन्नार्तिहरे प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वम् त्वमीश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपामस्वरूपस्थितया त्वयैदोप्यायते कृष्णमलङ्घ्यवीर्ये त्वम् वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजम् परमासि माया सम्मोहितम् देवि समस्तमेतत्त्वम् वै प्रसन्ना भुवि मुक्तिहेतुः विद्या समस्तास्तव देवि भेदा श्रियः समस्ता सकला जगत्सु त्वयैकया पूरितमम् वयैतत्काले स्तुतिस्तव्यपरापरोक्तिः सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वम् सुतासु यदेकाः भवन्तु परमोक्त्या सर्वस्य बुद्धिरूपेण जनस्य संस्कृते स्वर्गापवर्गजे देवी नारायणि नमोऽस्तुते काष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपगतौ शक्ते नारायणि नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सृष्टिस्थितिविनाशानाम् शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणि नमोऽस्तुते शरणागतदीनार्थ परित्राणपरायणे सर्वस्याद्यहरे देवी नारायणि नमोऽस्तुते हंसयुक्तविमानस्ते ब्रह्माणि रूपधारिणि कौशाम् रक्षतिके देवी नारायणि नमोऽस्तुते त्रिशूलचन्द्रायुधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते मयूरकुक्कुटवृते महाशक्तिधरे नगे कौमारी रूपसंस्थाने नारायणि नमोऽस्तुते शङ्खचक्रगदाशार्गीतपरमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोऽस्तुते वीरोग्रमहाचक्रे दंश्रोधृतवसुन्धरे वरारूपिणि शिवे नारायणि नमोऽस्तुते नृसिंहरूपेण हन्तुम् दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्री नारायणि नमोऽस्तुते शिवदूतीस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते दंष्ट्राकालवदने शिरोमालाविभूषणे चामुण्डे मुण्डवदने नारायणि नमोऽस्तुते लक्ष्मीलक्ष्मी महाविद्ये श्रद्धे पुष्टिस्वदे ध्रुवे महारात्रि महाविद्ये नारायणि नमोऽस्तुते मेधे सरस्वती वदे भूतिवा प्रवितांसि नियते त्वम् प्रसीदेशे नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तुते एतत्ते वदनम् सौम्यम् लोचनत्रयभूषितम् पातु नः सर्वभीतिभ्यः कात्यायनि नमोऽस्तुते ज्वालाकालमत्युग्रमशेषासुरसूदनम् त्रिशूलम् पातु नो भीतेर्भद्रकाली नमोऽस्तुते हिनस्तदैत्यतेजांसि स्वनेना पूर्यया जगत् सा घण्टा पातु नो देवी पापेभ्यो न सुतानिव असुरास्य सापङ्को चर्चितस्ते करोचुला शुभाय खड्गो भवतु चण्डिके त्वाम् नता वयम् लोकानशेषानपहंसि दुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानाम् न विपन्नराणाम् त्वामाश्रितायाश्रयताम् प्रयान्ति एतत्कृतम् यत्कथनम् तयाद्य धर्मद्विषाम् देवि महासुराणाम् रूपैरनेकैर्बहुधात्ममूर्तिम् कृत्वाम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेषु वाद्येषु वाक्येषु च कात्वदन्या ममत्वकर्तेति महान्धकारे विभ्रामयत्येतदतीव विश्वम् रक्षांसि यत्रोग्रविशाश्रनागा यत्रारयोदस्युबलानि यत्र तावानरो यत्र तथाप्तिमध्ये तत्र स्थिता त्वम् परिपासि विश्वम् विश्वेश्वरी त्वम् परिपासि विश्वम् विश्वात्मका धारयसीति विश्वम् विश्वेशवन्द्या भवती भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः देवी प्रसीद परिपालय नोरिभीतेर्नित्यम् यथा सुरवधादनैव सद्या पापानि सर्वजगताम् प्रशमम् नयाशु उत्पातपाकजनितांश्रमोपसर्गान् प्रणतानाम् प्रसीद त्वम् देवि विश्वार्तिहारिणि त्रैलोक्यवासिनामीट्ये लोकानाम् वरदा भव देव्युवाच वरदाहम् सुरगणा परम् यन्मनसेच्छत तम् वृणध्वम् प्रयच्छामि जगतामुपकारकम् देवाऊचुः सर्वाबाधाप्रशमनम् त्रैलोक्यस्याखिलेश्वरी
एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् देव्युवाच वैवस्वतेऽन्तरे प्राप्ते 28मे युगे शुम्भो निशुम्भश्चैवान्यामुत्पत्स्येते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनि पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचिस्तान् सुरानुवान् भक्ष्यन्त्याशतानुग्रान् वैप्रचिस्तान् महासुरान् रक्ता गङ्गा भविष्यन्ति दाडिमी कुसुमोपमाः ततो माम् देवताः स्वर्गे मर्त्यलोके च मानवाः सुवन्तो व्याहरिष्यन्ति सततम् रक्तदन्तिकाम् भूयश्च शतवार्षिक्यामनावृष्ट्यामनम्बसि मुनिवः संसुता भूमौ सम्भविष्याम्ययोनिया ततश्च तेन नेत्राणाम् निरीक्ष्यामि यन्मुनिम् कीर्तयिष्यन्ति मुनिजाः शताक्षीमिति माम् तथा ततोऽमखिलम् लोकमात्मदेहसमुद्भवैः मदयिष्यामि सुराशाकैरावृष्टे पुराणधारकैः शाकम्भरीति विख्यातिम् तदा यास्याम्याम् भुवि तत्रैव च वदिष्यामि दुर्गमाख्यम् महासुरम् दुर्गादेवीति विख्यातम् तन्मे नाम भविष्यति पुनश्चाहम् यदा भीमम् रूपम् कृत्वा हिमाचले रक्ष्यांसि वक्ष्ययिष्यामि मुनीनाम् प्राणकारणात् तदा माम् मुनयः सर्वे स्तोष्यन्त्यानम् प्रमूर्तया भीमादेवीति विख्यातम् तन्मे नाम भविष्यति यदा रुणाख्यस्त्रैलोक्ये महाबाधाम् करिष्यति तदा अहम् भ्रामरम् रूपम् कृत्वा सङ्ख्येय षट्पदम् त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरम् ब्राह्मणीति च माम् लोकाः सदा स्तोष्यन्ति सर्वथा इत्थम् यदा यदा बाधा दानभोक्ता भविष्यति तदा तदावतीर्याहम् करिष्याम्यति संशयम् जगदम्बार्पणमस्तु ॐ नमश्चण्डिकायै ॐ देव्युवाच एभिस्तवैश्च माम् नित्यम् स्तोषते यः समाहितः तस्याहम् सकलाम् बाधाम् नाशयिष्याम्य संशयम् मधुकैटवनाशम् च महिषासुरघातनम् कीर्तयिष्यन्ति एतद्वद्वशम् शुम्भनिशुम्भयोः अष्टम्याम् च चतुर्दश्याम् नवम्याम् चैकजेत्सा श्रोष्यन्ति चैव ये भक्त्या नमो माहात्म्यमुत्तमम् तदेषाम् दुष्कृतम् किञ्चित् दुष्टो तथा न जावता वदिष्यन्ति दारिद्र्यम् न चैवेष्टवियोजनम् शत्रुतो न भयम् कस्य दश्रुतो वा न राजतः निशस्त्रान्नतो योगात् कदाचित् सम्भविष्यति तस्मान्ममैतन्माहात्म्यम् पठितव्यम् समाहितैः श्रोतव्यम् च तदा भक्त्या परम् सनयनम् ततो उपसर्गानिशेषांसु महामारी समुद्भवा तदा त्रिविधमुत्पातम् माहात्म्यम् शमयेन्मम यत्रैतत्पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यम् तत्र मे स्थितम् बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वम् ममैतच्चरितमुच्चार्यम् श्राव्यमेव च जानता जानता वापि बलिपूजाम् तथा कृताम् तदेशिष्याम्यहम् प्रीत्या वह्निहोमम् तथा कृतम् शरत्काले महापूजा क्रियते या च वार्षिकी तस्याम् मैतन्माहात्म्यम् श्रुत्वा भक्तिसमन्विता सर्वा बाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा मैतन्माहात्म्यम् तथा चोत्पत्तयः शिवाः पराक्रमम् च युद्धेषु जायते निर्भयः पुमान् विभवः संशयम् यान्ति कल्याणम् चोपपद्यते नन्दते च कुलम् पुंसाम् माहात्म्यम् मम शृण्वताम् शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यम् शृणुयान्नो उपसर्गाशमम् यान्ति ग्रहपीडाशदारुणाः दुःस्वप्नम् च निरदिष्टम् सुस्वप्नमुपजायते बालग्रहाविभूतानाम् बालानाम् शान्तिकारकम् सङ्गातभेदे जनाम् मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणाम् बलानिकरम् परम् रक्षोभूतृषाचानाम् पठनादेव नाशनम् सर्वम् ममैतन्माहात्म्यम् मम सन्निधिकारकम् पशुपुष्पार्घ्यधूपैश्च गन्धदीपैः सतोत्तमैः विप्राणाम् भोजनैर्होमैः प्रोक्षणीयैरानिशम् अन्यैश्वर्यैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे कृते सास्मिन् सकृते श्रुते श्रुतमहरति पापानि तथारोग्यम् प्रयच्छति रक्षाम् करोतु भूतेभ्यो जन्मनाम् कीर्तनम् मम युद्धेषु चरितम् जन्मे दुष्टदैत्यनिबर्हणम्
तस्मिन् श्रुते वैरिकृतम् भयम् पुंसाम् न जायते युष्माभिस्तुतो याश्च ब्रह्मर्षिविकृताः ब्रह्मणा जगदास्तास्तु प्रयच्छन्ति शुभाम् दिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारिताः दस्युर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रान्यातो वा वने वा वनाश्रुभिः राज्ञा क्रुद्धेन चाज्ञप्तो वद्यो बन्धगतो विवा आकुर्णितो वा तेन सुतः पोते महार्णवे प्रदत्सु चापि शस्त्रेषु सङ्ग्रामे वृषदारुणे सर्वा बाधासु होरासु वेदनाभ्यर्जतोऽपि वा स्मरन्मनैतच्चरितम् नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तः दूरादेव पलायन्ते स्मरतश्चरितम् मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानाम् तत्रैवान्तरदीयतो तेऽपि देवानिराधनङ्गा स्वाधिकारान्यथा पुरा यज्ञभागमुजः सर्वे चक्रुर्विनियतारयः दैत्याश देव्या निहते शुम्भे देवरुपौ युधि जगति ध्वंसिनी तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमायुः एवम् भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूपो जगतः परिपालनम् तैतन्मूयते विश्वम् सैव विश्वम् प्रसूयते सा याचिता विज्ञानम् तुष्टा वृद्धिम् प्रयच्छति व्याप्तम् तैतत्सकलम् ब्रह्माण्डम् मनुजेश्वरो महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव दृष्टिर्भवत्या स्थितिम् करोति भूतानाम् सैव काले सनातनि भवकाले नृणाम् सैव लक्ष्मीर्वृद्धिप्रदाग्रे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते सा सम्पूजिता पुष्पे धूपगन्धादिभिः ददाति वित्तम् पुत्रांशो मतिधर्मेण गतिम् शुभाम् जगदम्बार्पणमस्तु ॐ नमश्चण्डिकायै ॐ ऋषिर्वाच एतत्ते कथितम् भूप देवी माहात्म्यमुत्तमम् एवम् प्रभावा सा देवी एदम् दास्यते जगतो विद्या तथैव कृते भगवद्विष्णुमाया या त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैः महाराज शरणम् परमेश्वरीम् आराधिता सैव नृणाम् भोगस्वर्गापवर्गदा मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः सनराधिपः प्रणिपत्य महाभागम् तमुशंशम् श्रितव्रतम् निर्विण्णोऽतिमुहूर्तेन राज्यापहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थम् माया नदीम् पूरितसंस्था स च वैश्यस्तपस्ते ते देवी सूक्तम् परम् जपम् तौ तस्मिन् पुरने देव्या कृपामूर्तिरिमहीमहीम् अर्हणाम् च कृतस्तस्या पुष्पधूपाग्निदर्पणैः यदाहारौ यदाहारौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिम् चैव निजगात्राश्रुकुक्षितम् एवम् समाराधयतो स्थितिर्वर्षैर्यदात्मनोः प्रदुष्टा जगद्रात्रि प्रत्यक्षम् प्राह चण्डिका देव्युवाच यत्प्रार्थते त्वया भूप त्वया च कुलनन्दन मत्तस्तत्प्राप्यताम् सर्वम् प्रदुष्टा ददामि ततो मार्कण्डेय उवाच ततो पव्रेतिपो राज्यमनुकृष्णम् शून्यजन्मनि अत्रैव निजम् राज्यम् हतशत्रुबलम् बलात् सोऽपि वैश्यस्ततो ज्ञानम् वग्ने निर्विण्णमानसा ममेत्यमिति प्रार्थ्य शृङ्गविच्युतिकारकम् देव्युवाच स्वल्पैर्हो वेन्द्रवते स्वम् राज्यम् प्राप्स्यते भवान् हत्वा रिपूनस्खलितम् तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्यो जन्मदेवापि वस्तुतः सावर्णिको नामानुर्भवान् भूय भविष्यति वैश्यवर्यज्ञायश्च बलोस्मत्तोऽभिवाञ्छितः तम् प्रयच्छामि संसिद्धे तव ज्ञानम् भविष्यति मार्कण्डेय उवाच इति तत्त्वादयो देवी यथा विलसितम् फलम् बभूवान्तरिता सद्यो भक्त्या ताभ्याम् विष्टुता एवम् देव्यावरम् दत्त्वा सुरतः क्षत्रियश्वः सूर्याज्जन्म समासाद्यो सावर्णिर्भविता मनुः ॐ सावर्णिर्भविता मनुः जगदम्बार्पणमस्तु खड्गिनी शूर्णी घोरा कदिनी चक्रिणी तथा शङ्खिनी चापणी बाणो भुषण्डी परिधायता हृदयाय नमः शूलेन पायिनो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन पाहि चापज्यानिस्वनेन च शिरसे स्वाहा प्राच्याम् रक्षपतीच्याम् च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्याम् तथेश्वरी शिखायै वषडो सौम्यानि यानि रूपाणि त्रैलोके विचरन्ति ते यानि चात्यर्थघोराणि त्रैदशासनाम् तथा भुवम् कवचायुः करविशूलगदादीनि यानि शास्त्राणि तेऽम्बिके
करपल्लवसङ्गीनीतैरस्मान् रक्ष सर्वतः नेत्रत्रयाय वंषटो सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्रायिनो देवी दुर्गे देवी नमोऽस्तुते अस्त्राय पटो विद्युद्धामसमप्रभाम् निरपदे स्कन्दस्थिताम् भीषणाम् कन्याभिकरवालखेटविलसद्धस्ताभिलासेविताम् हस्तैश्चक्रगदाशिखेटविशिखांश्चापम् गुणम् तर्जनीम् बिभ्राणामनलात्मिकाम् शशिधराम् दुर्गाम् त्रिनेत्राम् भजे नमो देव्यै महादेव्यै शिवायै सततम् नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मृताम् रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्द्ररूपिण्यै सुखायै सततम् नमः कल्याण्यै प्रणताम् वृद्ध्यै सिद्ध्यै कूर्मो नमो नमः नैऋत्यै भूभृताम् लक्ष्म्यै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपालायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततम् नमः अतिसौम्यादिरौद्रायै दास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानाम् चाखिलेषु या भूतेषु सततम् तस्यै व्याप्यदेव्यै नमो नमः चितिरूपेण या कृष्णमेतद्व्याप्योऽस्थिता जगतो नमस्तस्यै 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 नमो नमः सुस्तास्मरे पूर्वमेष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदा
या साम्प्रतम् चोद्धतैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्तिना सर्वा पदो भक्तिविनम्रमूर्तिभिः जय दुर्गे जय दुर्गे जय दुर्गे शिव दुर्गे शिव दुर्गे शिव दुर्गे अम्बे